गणपति अथर्वशीर्ष। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कलिन्दं ब्रह्मासि त्वं साक्षात्मासि नित्यं नृत्यं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवानुजानं शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोधात्तात् अवाधरात्तात् सर्वतो मा पाहि पाहि समन्तात्। त्वं वाङ्मयं चिन्मयः त्वं सच्चिदानन्द त्वां नन्दमयं स्वं ब्रह्ममयः त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वमिदमेशति सर्वजगदिदं त्वमि प्रत्येति त्वं भूमिरपो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्व अग्निस्त्व वायुस्त्व सूर्यस्त्व चन्द्रमास्त्व सरोमः गणादिपूर्णवच्चार्य वर्णादि तदनन्तरम् अनुस्वार परन्तरः अर्धेन्तुलं सितं तोरणं तारणें मृदं च एतत् मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तितरूपं ज्ञानसन्धानं बिन्दुतरूपं ज्ञानसन्ध्यानं सहिता सन्धि शैष गणेश विद्या गणकर्षि निश्चद्रायि छन्दः गणपति देवता। ओम गम गणपते नमः। एकदन्ताय विघ्नहे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रक्तं लम्बोदरं शूर्पकर्णं रक्तवाससं रक्तगन्धायुक्तं सुपूजितं रक्तैः पुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुचितम् अविर्वृत्तस्य सृष्टादो पुरुषात् परम् एवं ध्यायन्ति यो नित्यं योगिनावरः। नमो व्रापते नमो गणपते नमो प्रथमपते लंबोदराय एकदंताय शिवसुताय श्री वरदमूर्ते नमो नमः। ओम सहनावतु सहनौ भुनक्तु सवीर्यकर्वावै तेजस्विना वधितमस्तु मा विद्विषावै। ओम शांति शांति शांति।